எப்படி இந்த காலேஜ் யூனிவர்சிட்டியில் செமினார்கள்லாம் நடத்துகிறாளோ அது மாதிரி நிறைய சபைகள்லாம் நடத்தி நிறைய ரிசர்ச் எல்லாம் பண்ணி வேதங்கள் நமக்காக வந்திருக்கு. வேதாக சர்வஹிதார்த்தாய, அந்த வேதங்களை சரியான முறையில் பாதுகாத்து வித்யை ரட்சிப்போம், வித்வான்களை போஷிப்போங்கிற நல்ல உத்தேசத்தோட இந்த காரியக்கிரமங்கள் மேன்மேலும் வருஷா வருஷம் ஒவ்வொரு ப்ரோக்ராமை இது மாதிரி செலக்ட் பண்ணி எடுத்துட்டு இந்த ரிக்வேத பிரச்சாரம், வேத பிரச்சாரம்காக எல்லாரும் சேர்ந்து வேலை பண்ணி எந்த ஒரு உத்தேசத்துக்காக பெரியவா அந்த காலத்தில் 17 ரூபாயிலேருந்து ஆரம்பித்து நட்சத்திர காணிக்கைன்னு ஆரம்பித்து அவளுக்கெல்லாம் பிரசாதங்கள்லாம் அனுப்பிச்சு அப்படி ஒரு சமுதாய இயக்கமாக இதை பண்ண. அதனால எல்லாரும் ஈடுபட்டுக்கணும், அதில் எல்லாரும் ஈடுபட்டுக்கணுங்கிறது தான் ஆஸ்திகா. எல்லாருமே இந்த வேத வித்தியை வளர்க்கறதுல, சாஸ்திர வித்தியை வளர்க்கறதுல ஈடுபடணும். ஹர ஹர நம பார்வதி பதயே, ஹர ஹர மகாதேவ. अथ प्रथमाष्टके षष्ठोऽध्यायः। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। इन्द्रो मदाय मदाय वावृधे वावृधे शवासे ववृध इति ववृधे शवासे वृत्रः वृत्रः नृभिः वृत्रहेति वृत्राः नृभिरिति तमित् इन्महत्सु महत्स्वादिषु महत्स्विते महत्सु आदिषूत ऊते ईमर्भे अर्भे हवामहे हवामहे सह सवाजेषु वाजेषु प्रणाः नो विशत् अविशदित्यहविशत् असिः हिवीर वीरसेन्याः सेन्योऽसि असि भूरि भूरिः परादधिः परादधिरिति परादधिः असि दभ्रस्य दभ्रस्य चित् चिद्वृधः वृधो यदहमानाय यदहमानाय शिक्षसि शिक्षसि सुन्वते सुन्वते भूरि भूरि ते ते वसु वस्विति वसु यदुदीरहते उदीरात आजयाः उदीरात इत्युत् ईरहते आजयो धृष्णवे धीयते धीयते धना धनेति धना युक्ष्वा मदच्युता मदच्युता हरी मदच्युतेति मदच्युता हरीकं हरि इति हरी कं हनाः हनः कं कं वसौ वसौ ततः तथोऽस्मान् अस्मान् इन्द्र इन्द्रवसौ वसौ ततः तथ इति तथा क्रत्वा महान् महान् अनुष्वधम् अनुष्वधम् भीमः अनुस्वधमित्यानुस्वधम् भीम आवा आवृधे वावृधे शवाः ववृध इति ववृधे शव इति शवाः शय ऋष्वः ऋष्व उपाकयोः उपाकयोर्नि निशिप्री शिप्री हरिवान् हरिवान् दधे हरिवानिति हरिवान् दधे हस्तायोः हस्तायोर्वज्रम् वज्रामायसम् आयसमित्या आयसम् आपप्रौ अप्रौ पार्थिवम् पार्थिवम् रजाः रजो बब्धधे बब्धते रोचना रोचना दिवि दिवीति दिवि न त्वावान् त्वावान् इन्द्र त्वावानिति त्वावान् इन्द्रकः कश्चन चन न जातः जातो न जहनिष्यते जनिष्यतेति अत विश्वम् विश्वम् ववक्षिथ ववक्षिथेति ववक्षिथ यो अर्यः अर्यो मर्तभोजहनम् मर्तभोजहनम् पराददाति मर्तभोजानमिति मर्तभोजानम् पराददाति दाशुषे पराददातीति पराददाति दाशुष इति दाशुषे इन्द्रो अस्मभ्यम् अस्मभ्यम् शिक्षतु शिक्षतु विभाजा भजा भूरि भूरि ते ते वसु। वसु भक्षीय तव राधासः इति राधासः मदे मदेहि मदे इति मदे मदे हिनाः नो ददिः ददिर्यूथा यूथा गवाम् ऋजुक्रतुरित्युजुक्रतोः सङ्गृभाय पुरु शतोभाया हस्त्या वसु शिशीहि राज आभार भरेति भर मादयस्व सुते सटा शवासे शूर राधासे इति राधासे विद्माहि हित्वा त्वा पुरुवसुमिति पुरुवसुम् उपकामान् ससृज्महेथा अथा आनः नोविता अविता भाव भवेति भव एते ते त इन्द्र जन्तवो विश्वम् पुष्यन्ति वार्यमिति वार्यम् अन्तर्हि हि ख्यो जनानामर्यः अर्यो वेदो अदा आशुषाम् तेषान्नः नो वेद आभार भरेति भर उपो इत्युपो शृणुहि गिरो मघावन्निति मघवन् माताथा इव अताथा इवेत्यताथाः इव यदानाः नः सूनृता आवतः कराः सूनृता आवत इति सूनृता आवतः कर आदर्थजा आसे अर्थजा आस इत्योजा योजानो इन्द्र ते हरि इति हरि अक्षन्नमी मदन्त ह्यव अवप्रियाः प्रिया अधूषतेत्याधूषत अस्तोषतः स्वभानवो विप्राः स्वभानवयति स्वाभानवः विप्रा नविष्ठजा मती योजान्विन्द्रते हरि सुसन्दृशम् त्वा सुसन्दृशमिति सुसन्दृशम् त्वा वयम् मघावन् वन्दिषीमहि मघावन्निति मघवन् वन्दिषीमहीति वन्दिषीमहि प्रणूनम् पूर्णबन्धुरस्तुतः पूर्णबन्धुरजिति पूर्णबन्धुरः स्तुतो याहि वशान् अनुयोजा योजान्विन्द्रते हरि सखा घातम् वृषाणम् रथमधि तिष्ठाति गोविदमिति गोविदम् यः पात्रम् हारियोजनम् पूर्णम् हारियोजनमिति हारियोजनम् पूर्णमिन्द्र चिके एतत् योजान्विन्द्रते हरि ते अस्तु दक्षिणः उत सव्यः शतक्रतो इति शतक्रतो तेन जायामुप प्रियाम् मन्दानो याह्यन्धासः अन्धासो योजान्विन्द्रते हरि युनज्मिहिते ते ब्रह्माणा केशिना हरि उप हरि इति हरि उप प्रजा याहि दधिषे कभस्त्योरति कभस्त्योः उत्त्वा त्वा सुदासो रभसा अमन्दिषुः पूषन्वान् वज्रिन् पूषन्वानिति पूषन्वान् वज्रिन् समुपज्ञा ऊङ्गित्यो पत्न्या अमद इत्यामदः अश्वापति प्रथमः अश्वपतीत्यश्वपति प्रथमो गोषु गच्छति सुप्रावीरिन्द्र सुप्रावीरिति सुप्रावीः इन्द्रमर्त्याः मर्त्यस्तव तवोतिभिः ऊतिभिरित्योतिभिः समित् यत्पृणक्षि वसूनाम्। वसूना भवीयसा सिन्धुमापाः आपो यथा यथाभिताः अभितो विचेतसः विचेतस इति विचेतसः आपो न देवीः देवीरुपा उपहयन्ति यन्ति होत्रियम् होत्रियमवः अवः पश्यन्ति पश्यन्ति वितातम् यथा वितातमिति यथा रजाः रज इति रजाः प्राचैर्देवासाः देवासः प्रणहयन्ति नयन्ति देवजम् ब्रह्मप्रियम् देवयुमिति देवायुम् ब्रह्मप्रियम् जोषयन्ते ब्रह्मप्रियमिति ब्रह्मप्रियम् जोषयन्ते वरा इवेति वराः इव अधिध्वजोः द्वयोररथाः अरथा उक्ष्यम् उक्ष्या अम्बचाः वचो यतस्रुचा मिथुना यतस्रुचेति यतस्रुचा मिथुनाया या सपर्यताः सपर्यत सपर्यताः असंयत्तो व्रते असंयत्त इत्यसंयत्तः व्रते ते क्षेति पुष्यहति भद्रा शक्तिः शक्तिर्यतः पानाय सुन्वत इति सुन्वते अङ्गीराः प्रथमम् दधिरे वजा इद्धाग्नायः शम्या इद्धाग्नाय इति इद्धा अग्नयः शम्या ये सुकृत्यजेति सुकृत्यजा सर्वम् पनेः समः विन्दन्त भोजातम् भोजातमश्वा अश्वावन्तम् गोमन्तम् अश्वावन्तमित्यश्ववन्तम् गोमन्तमापशुम् गोमन्तमिति गोमन्तम् आपशुम् पशुन्नराः नर इति नराः यज्ञैरथर्वा प्रथमः पतस्तः ते तताः ततः सूर्याः सूर्यो व्रतपाः व्रतपा वेनः व्रतपायति व्रतपाः वेन आजहति अजनीत्याजनि आगाः गा आजदुशना उशना काव्यः सता यमस्य जातममृतम् अमृतं यदामह इति जदामहे बर्हिर्वा यत् स्वपत्याय वृज्यते स्वपत्यायेति सु अपत्याय वृज्यतेऽर्कः अर्को वा श्लोकमाघोषहते आघोषहते दिवि आघोषादयत्याघोषहते दिवीति दिवि ग्रावा यत्र वदहति कारुरुक्ष्याः उक्ष्या अस्तस्य तस्येत् इन्द्राः इन्द्रो अभिपित्वेषु रञ्जते अभिपित्वेष्वित्याभिपित्वेषु रञ्जते रञ्जते असा आविसोमाः सोमाः इन्द्रते ते शविष्ठ धृष्णवागाहि धृष्णो इति धृष्णो आगाहि गहीते गहि आत्वा त्वा पृणक्त्विन्द्रियम् रजाः ततः सूर्याः सूर्यो न रश्मिभिः रश्मिभिरिति रश्मिभिः इन्द्रमित् इद्धरी हरी वहतः हरी इति हरी वहतो प्रातिधिष्ठशवसम् अप्रातिधिष्ठशवसमित्यप्रातिधिष्ठशवसम् ऋषेहिताम् च स्तुतीः स्तुतिरुप उपयज्ञम् यज्ञम् च मानुषाणामिति मानुषाणाम् आतिष्ठ तिष्ठ वृत्रहन् रथम् वृत्रहन्निति वृत्रहन् रथं युक्ता ते ब्रह्माणा हरी हरी इति हरी अर्वाचीनं सुते ते मनाः मनो ग्रावा कृणोतु वक्नुनेति वक्नुना इममिन्द्र इन्द्रसुतं पिब ज्येष्ठम् ज्येष्ठममर्त्यम् मदम् मदमिति मदम् शुक्रस्य त्वाभि अभ्यक्षरन् अक्षरन् धारा आह धारा ऋतस्य सातहते सतात इति सतहते इन्द्राय नूनमर्चत अर्चतोक्षाणि उक्षाणि च ब्रवीतन। ब्रवीतनेति ब्रवीतना सुता आमत्सुः अमत्सुरिन्दावः इन्दावो ज्येष्ठम् नमस्यता सहाः सह इति सहाः नकिष्ट्वत् त्वद्रथीतारः रथीतारो हरिः रथिता रजते रथितारः हरि यत् हरि इति हरिः यदिन्द्र इन्द्र यच्छासे इति यच्छासे नकिष्ट्वा त्वानो अनो मज्मना नकेः नके स्वश्वाः स्वश्वा आनशे स्वश्व इति सु अश्वाः आनशजित्या आनशे यदेकाः एक इत् यद्विदजाते विदजाते वसु विदजातजिते विदजहते वसु मत्ता आय मत्ता आय दाशुषे दाशुष इति दाशुषे ईशा आनो अप्रातिष्कुतः अप्रातिष्कुत इन्द्राः अप्रातिस्कुत यत्यप्रातिस्कुतः इन्द्रो अङ्ग अङ्गेत्यङ्ग कदा मर्तामराधतम् अराधतम् पता क्षुम्पहमिव स्फुरत् क्षुम्पामिवेति क्षुम्पम् इव स्फुरतिति स्फुरत् कदा नाः न शुश्रवद्गिराः गिर इन्द्राः इन्द्रो अङ्ग अङ्गेत्यङ्ग यश्चेत् चेद्धे हित्वा वा बहुभ्य आसुतावाट् बहुभ्य इति बहुभ्यः आसुतावाट् सुतावाङ् आविव आसति सुतवानिति सुतवाट् आविव आसतीत्याविव आसति उग्रं तत् तत्पत्यते पत्यते शवाः शव इन्द्राः इन्द्रो अङ्ग अङ्गेत्यङ्ग स्वादोरित्था इत्था विषूपताः विषूपतो मध्वाः विषुपतजते विषुपताः मध्वः पिबन्ति गौर्याः गौर्या अयते गौर्याः या इन्द्रेण सयावारीः सयावारीर्वृष्णा सयावारीरते सयावारीः वृष्णा मदन्ति शोभते वस्वेः वस्वीरनो अनुस्वराज्यम् स्वराज्यमिति स्वराज्यम् ता अस्य वृषणायुवः सोमम् वृषणायुवयते वृषणायुवाः सोमम् श्रीणन्ति पृष्णाजः इति पृष्णाजः प्रिया इन्द्रस्य धेनवो वज्रम् हिन्वन्ति सायाकम् वस्वीः वस्वीर्णस्वराज्यम् ता अस्य नमसा सहाः सहस्सपर्यन्ति प्रचेतसः इति प्राचेतसः व्रतान्यस्य अस्य सश्चिरे पुरोणि पूर्वचित्तये वस्वीः पूर्वचित्तय इति पूर्वचित्तये वस्वीर्णस्वराज्यम् इन्द्रो दधीचो अस्तभिर्वृत्राणि अस्तभिरित्यस्थाभिः वृत्राण्यप्रातिष्कुतः अप्रातिस्कुतयत्यप्रातिस्कुतः जघाना नवतीर्नव नवेति नव इच्छन्नश्वस्य अश्वस्य यच्छिराः शिरः पर्वातेष्वपश्चिरम् अपश्चिरमित्यपश्चिरम् तद्विहितत् विदच्छर्यना वहति शर्यनावतीति शर्यना वहति अत्राह अह गोरः अमन्वत नाम त्वष्टोः त्वष्टोरपीच्यम् अपीच्या अविद्यापीच्यम् इत्था चन्द्रमासो गृहजिते गृहे को अद्य युङ्क्ते धुरिगाः ऋतस्य शिमीपतो भाविनाः शिमीपत इति शिमीपतः भाविनो दुर्हृणाजोनिति दुर्हृणाजोन् आसन्नीशोन् हृत्स्वसाः आसन्नीशोनित्यासन्न ईशोन् हृत्स्वसो मजोभून् हृत्स्वसजते हृत्स्वो असाः मजोभून्यः मजोभूनिति मजः भून् इजे एषाम् भृत्याम् ऋणधात् सदीवात् जीवातिः जीवात् कयि ईशते तुज्यते कः को विभाजकः को मंसते सन्तमिन्द्रम् इन्द्रम् कः को अन्तीत्यन्ति कस्तोकाय कयि भाज। इभा आयोता उत राजे राजेधि अधिब्रवत् ब्रवत्तन्वे तन्वे एकः को जना आय जनायेति जना आय को अग्निम् अग्निमीट्टे ईट्टे हविषा हविषा घृतेन घृतेन सृचा सृचा यजातै यजाता ऋतुभिः ऋतुभिर्ध्रुवेभिः ऋतुभिरित्यृतुभिः ध्रुवेभिरिति ध्रुवेभिः कस्मै देवाः देवा आवाहान् आवाहान् आशु होम होमकः कोमं सते वंसते वीतिहोत्रः वीतिहोत्रः सुदेवः वीतिहोत्रजते वीतिहोत्रः सुदेव इति सुदेवः त्वमङ्ग अङ्गप्र प्रशंसिषः शंसिषो देवः देवः श्रविष्ठ श्रविष्ठमर्त्यम् मर्त्यमिति मर्त्यम् न त्वत् त्वदन्यः अन्यो मघवन् मघवन्नस्ति मघवन्निति मघवन् अस्ति मर्डिता मर्डितेन्द्र इन्द्र ब्रवीमि ब्रवीमि ते वचाः वच इति वचाः मा ते राधांसि राधांसि मा ते त ऊतजाः ऊतजो वसो वसोऽस्मान् वसो इति वसो अस्मान् कदा कदा आचना चनादभन् दभन्निति तभन् विश्वा च नः न उपमिमीहि उपमिमीहि मा आनुष उपमिमीहीत्युपमिमीहि मानुषवसोनि वसोनि चर्षणिभ्यः चर्षणिभ्य इति चर्षणिभ्यः येत्या प्राये ये शुम्भन्ते शुम्भन्ते जनाजः जनाजो न सप्ताजः सप्ताजो यामन् यामन् रुद्रस्य रुद्रस्य सूनवाः सूनवः सुदंसासः सुदंसासदिति सुदंसासः रोदासीः रोदासि इति रोदासि हि मरुताः मरुतश्चक्रिरे चक्रिरे वृधे वृधे मदन्ते मदन्ते वीराः वीरा विरथेषु विरथेषु घृष्वाजः घृष्वाज इति घृष्वाजः तवुक्षितासाः उक्षितासो महिमानम् महिमानः माशत आशत दिवि दिवि रुद्रासाः रुद्रासो अधि चक्रिरे चक्रिरे सदाः सद इति सदाः अर्चन्तो अर्कम् अर्कम् जनयन्तः जनयन्त इन्द्रियम् इन्द्रियमधि अधिश्रियाः श्रियो दधिरे दधिरे पृश्निः मातरः पृश्निः मातर इति पृश्निः मातरः गोमा आतरो यत् गोमा आतर इति गो मा आतरः यच्छुभयन्ते शुभयन्ते अञ्जिभिः अञ्जिभिस्तनूषु अञ्जिभिरित्यञ्जिभिः तनूषु शुभ्राः शुभ्रा दधिरे दधिरे विरुक्मातः विरुक्मात इति विरुक्मातः बाधन्ते विश्वम् विश्वमभिमातिनम् अभिमातिनमप अभिमातिनमित्यभिमातिनम् अपवर्त्मा अहनि वर्त्मा अहन्येषाम् येषामनु अनुरीयते रीयते घृतम् घृतमिति घृतम् बीजे ये भ्राजन्ते भ्राजन्ते सुमाखासः सुमाखासदृष्टिभिः सुमाखास इति सुमाखासः दृष्टिभिः प्रच्यावयन्तः दृष्टिभिरिदृष्टिभिः प्रच्यावयन्तो अच्युता प्रच्यवयन्त इति प्रच्यवयन्तः अच्युता चित् चिदोजसा ओजसेत्योजसा मनोजुभोजत् मनोजुभजते मनः जुवाः यन्मारुतः मरुतो रथेषु रथेष्वावृषव्रातासः आवृषव्रातासः वृषव्रातासः पृषातीः वृषव्रातास इति वृषव्रातासः पृषातीरयुग्ध्वम् अयुग्ध्वमित्ययुग्ध्वम् प्रयत् यत्रथेषु रथे एषु पृषातीः पृषातीरयुग्ध्वम् अयुग्ध्वम् वाते वाचे अद्रिम् अद्रिम् मरुतः मरुतो रंहयन्तः रंहयन्त इति रंहयन्तः उतारुषस्य अरुषस्य विश्यन्ति स्यन्ति धाराः धाराश्चर्मे एव चर्मे एवोदभिः चर्मे वेति चर्म इव उदभिर्वे उदभिरित्युदभिः युन्दन्ति उन्दन्ति भूम भूमेति भूम आवाह वो वहन्तु वहन्तु सप्ताजः सप्ताजो रघुष्यताः रघुष्यतो रघुपत्वा आनः रघुस्य रजते रघुस्यराः रघुपत्वा आनः। रघुपत्वा आनजिते रघुपत्वा आनः प्रजेगात जिगात बाहुभिः बाहुभिरते बाहुभिः सीदता बर्हिः आबर्हिः बर्हिरुरु उरुवाः वत्सदाः सदस्कृतम् कृतम् मारयध्वम् मरुतः मरुतो मध्वाः मध्वो अन्धासः अन्धासदित्यन्धासः ते एवर्धन्त अवर्धन्त स्वतापसः स्वतः वसो महित्वता स्वतापस इति स्वतापसः महित्वनानाकम् महित्वनेते महित्वरा आनाकम् नाकम् तस्थुः तस्थुरुरु उरुचक्रिरे चक्रिरे सदाः सद इति सदाः विष्णुर्यत् यद्धा हावहत् आवद्वृषाणम् वृषाणम् मदच्युतम् वयाः मदच्युतमिति मदच्युतम् वयो न सीदन् सीदन्नधि अधि बर्हिषि बर्हिषि प्रिये प्रिय इति प्रिये शूरा आइवेत् शूरा आइवेत् शूरा आह इव इद्युयोधयः युयोधयो न जग्माजः जग्माजश्रवस्यवाः श्रवस्यवो न पृतनासु येतिरे इति येतिरे भयं ते विश्वा भुवना मरुद्भ्याः मरुद्भ्यो राजा आनयिव मरुद्भ्य इति मरुद्भ्याः राजा आनयिव त्वेषसन्दृशः राजा आनयिवेति राजा आनः इव त्वेषसन्दृशो नराः त्वेषसन्दृशजिति त्वेषा सन्दृशः नर इति नराः त्वष्टा यत् यद्वज्रम् वज्रम् सुकृतम् हिरण्यजम् सुकृतमिति सुकृतम् हिरण्यजम् सहस्राभृष्टिम् स्वपाः सहस्राभृष्टिमिति सहस्रभृष्टिम् स्वपा अवर्तयत् स्वपा इति सु अपाः अवर्तयदित्यवर्तयत् धर्त इन्द्राः इन्द्रो नरि नर्यपांसि अपांसि कर्तवे हन् अहन् वृत्रन्निः निरपाम् अपामौब्जत् औब्जदर्णवम् अर्णवमित्यर्णवम् ऊर्ध्वं नुनुद्रेवतम् अवतन्ते त ओजसा तादृहाणम् चित् तदृहाणमिति तदृहाणम् चिद्विभिदुः विभिदुर्वि विपर्वहतम् पर्वहतमिति पर्वहतम् धवन्तो बाणम् मरुतः सुदानहवः सुदानावो मदे सुदानावयते सुदानहवः मदे सोमस्य रण्या आनि चक्रिर इति चक्रिरे जिह्मन्नुः नुद्रेवतम् अवतन्तया तया दिशा सिञ्चन् असिञ्चन्नुत्सम् उत्सम् गोतः माय तृष्णर इति तृष्णा ते आगच्छन्ति गच्छन्ति इमवासा अवासा चित्रभा आनवः कामम् चित्रभा आनवयते चित्रभा आनवः कामम् विप्रस्य तर्पयन्त धामाभिर्धामाभिः यावाः वः शर्मा शशमानाय सन्ति त्रिधातोनि दाशुषे त्रिधातोनीति त्रिधातोनि दाशुषे यच्छताधि अधीत्यधि अस्मभ्यन्तानि तानि मरुतो वियन्त रजिन्नाः नो धत्त वृषणः सुवीरमिति सुवीरम् मरुतो यस्य हि क्षये पाथा दिवो विमहसः इति विमहसः सुगोपातामो जनाः सुगोपातामजिति सुगोपातामः जन इति जनाः यज्ञैर्वा वा यज्ञवाहसः यज्ञवाहतो विप्रस्य यज्ञवाहसजिति यज्ञवाहसः विप्रस्य वा मतीनाम् मतीनामिति मतीनाम् मरुतः शृणुता हवमिति हवम् उत वा यस्य वाजिनो नो अनुविप्रम् विप्रमतक्षत अतक्षतेत्यतक्षत स गन्ता गोमहति व्रते गोमतेति गोमहति व्रतजति व्रते अस्य वीरस्य बर्हिषि सुतः सोमाः। सोमो दिविष्टिषु दिविष्टिष्विति दिविष्टिषु उक्थम् मताः मदश्च शस्यते शस्यत इति शस्यते। अस्य श्रोषन्तो शोषन्त्वाभुवाः आभुवाः भुवो विश्वा आह विश्वायः यश्चर्षणीः चर्षणीरभि अभीत्यभि सूरम् चित् चित्ससृषीः ससृषीरिषाः इष इतीषाः पूर्वेभिर्हि हितहताशिमा हृदाशिमशरद्भिः शरद्भिर्मरुतः शरद्भिरिति शरद्भिः मरुतो वयम् वयमिति वयम् अवोभिश्चर्षणीनाम् अवोभिरित्यवाहाभिः चर्षणीनामिति चर्षणीनाम् सुभगः सः सुभगजति सुभगाः सप्रहयज्यवः प्रयज्यवो मरुतः प्रयज्यवयति प्रयज्यवः मरुतो अस्तु अस्तु मर्त्याः मर्त्य इति मर्त्याः यस्य प्रजांसि प्रजांसि पर्षथ पर्षथेति पर्षथ शतमानस्य वा वानरः नरस्वेदस्य स्वेदस्य सत्यशपसः सत्यशपस इति सत्यशपसः विदा कामस्य कामस्य वेनातः वेनात इति वेनातः यूयं तत् तत्सत्यशपसः सत्यशपस आविः सत्यशपस इति सत्यशपसः आविष्कर्त कर्त महित्वना महित्वनेति महित्वना विद्याता विद्युता विद्युता रक्षाः विद्युतेति विद्युता रक्ष इति रक्षाः गुहाता गुह्यम् गुह्यन्तवाः तमो विजात यात विश्वम् विश्वमत्रिणम् अत्रिणमित्यत्रिणम् ज्योतिष्कर्ता कर्ता यत् यदुष्मसे उष्मसेत्युष्मसे प्रत्वक्षसः प्रतहपसः प्रत्वक्षस यति प्रत्वक्षसः प्रतहपसो विरप्शिनाः प्रतापस यति प्रतापसः विरप्शिनो न आनताः विरप्शिन यति विरप्शिनाः अना आनता अवीथुराः अवीथुरा ऋदेशिनाः ऋदेशिन यत्र देशिनाः दुष्टातमासो नृतः मासः दुष्टः तमास इति दुष्टतमासः नृतः मासो अञ्जिभिः नृतः मास इति नृतः मासः अञ्जिभिर्वे अञ्जिभिरित्यञ्जिभिः व्या आनज्रे आनज्रे केचित् चतुस्रा इव उस्रा इव स्तृभिः उस्रा इवेत्युस्राः इव स्तृभिरिति स्तृभिः उपह्वरेषु यत् बह्वरेष्वित्युपह्वरेषु यदचिध्वम् अचिध्वम् यजिम् यजिम् वजः इव मरुतः वजः इवेति वजाः इव मरुतः केनः चित् चित्पथा पथेति पथा श्चोतन्ति कोशाः कोशा उपहपः वो रथे एषु रथेष्वाघृतम् आघृतम् घृतमुक्षत उक्षता मधुवर्णम् मधुवर्णमर्चाते मधुवर्णमिति मधुवर्णम् अर्चातयत्यर्चाते एषामज्मे एषु अज्मे एषु विथुरेव रेजते विथुरेवेति विथुरा इव रेजते भूमिः भूमिर्यामे एषु यत् यद्धा हयुञ्जते युञ्जते शुभे शुभ इति शुभे ते क्रीलजाः क्रीलजो धुनायो भ्रातः ऋष्टजः स्वजम् भ्रातऋष्टजति भ्रातः ऋष्टजः स्वजम् महित्वम् पहनयन्त महित्वमिति महित्वम् पनयन्त धूताज इति धूताजः स हि स्वसृत् स्वसृत्पृषादश्वः स्वसृदिति स्वसृत् पृषादश्वो युवा पृषादश्व इति पृषाद अश्वः युवा गणः गणो ओया अया ईशानः ईशानस्तवेशीभिः तवेशेभिरावृहतः आवृतयत्यावृहतः असि सत्यः सत्यर्नजावा ऋणजावानेद्यः ऋणजावेत्रिणजावा अनेद्योऽस्याः अस्याधिजः धियः प्राविता प्राविताथ प्रावितेति प्राविता अथा वृषा वृषा गणः गण इति गणः पितुः प्रत्नस्य जन्माना पदामसि सोमस्य जिह्वा प्रजिगाति जिगाति चक्षसे चक्षसा यदे ईमिन्द्रम् इन्द्रम् शमे शं ऋक्वा आदः आशतात् आदित्। इन्नामानि नामानि यज्ञियानि यज्ञियानि दधिरे दधिर इति दधिरे श्रियसेकं कं भानुभिः भानुभिः सं भानुभिर्ते भानुभिः सम्मिमिक्षिरे मिमिक्षिरे ते रश्मिभिः रश्मिभिस्ते रश्मिभिर्ते रश्मिभिः तर्क्वाभिः ऋक्वाभिः सुखादजाः ऋक्वाभिरित्यृक्वाभिः सुखादज इति सुखादजाः ते वाशीमन्तः वाशीमन्त इष्मिनाः वाशीमन्त इति वाशीमन्तः इष्मिनो अभिईरवः अभिईरवो विद्रे विद्रे प्रियस्य प्रियस्य मारुतस्य धाम्नाः धाम्न इति धाम्नाः आविद्युन्मद्भिः विद्युन्मद्भिर्मरुतः विद्युन्मद्भिरिति विद्युन्मद्भिः मरुतः स्वर्गैः स्वर्गैरथेभिः स्वर्गैरिति सुअर्कैः रथेभिर्यात यात ऋष्टिमद्भिः ऋष्टिमद्भिरश्वः पर्णैः ऋष्टिमद्भिरित्यष्टिमद्भिः अश्वः पर्णैरित्यश्वः पर्णैः आवर्षिष्ठजा वर्षिष्ठजानः न ईशा ईशावजाः वजो न पप्तता पप्तता सुमाजाः सुमाजा इति सुमाजाः ते एरुणेभिः अरुणेभिर्वरम् वरमापिशङ्गैः आपिशङ्गैः पिशङ्गैः शुभे शुभेकम् कय्यान्ति यान्ति रथतोर्भिः रथतोर्भिरश्वैः रथतोर्भिरिति रथतोभिः अश्वैरित्यश्वैः रुक्मो न चित्रः चित्रस्वधीतीवान् स्वधीतीवान् पव्या स्वधीतिवानिति स्वधीतिवान् पव्या रथस्य रथस्य जङ्घनन्त जङ्घनन्त भूमा भूमेति भूमा श्रियेकम् कम्बाः वो अधि अधितनूषु तनूषु वाशीः वाशीर्मेधा मेधा वना वनाना कृणवन्ते कृणवन्त ऊर्ध्वा ऊर्ध्वेत्यूर्ध्वा युष्मभ्यङ्कम् कम् महरुतः मरुतः सुजाताः सुजातास्तु विद्युम्नासाः सुजाता इति सुजाताः तुविद्युम्नासो धनयन्ते तुविद्युम्नास इति तुविद्युम्नासाः धनयन्ते अद्रिम् अद्रिमित्यद्रिम् अह आनिगृध्राः गृध्राः परि पर्यावाः आवाः व आगोः आगोः अगुरिवाम् इमाम् धिजम् धिजम् वार्कार्याम् वार्कार्याम् च देवीम् देवीमिति देवीम् ब्रह्म कृण्वन्तः कृण्वन्तो गोतः मासो अर्कैः अर्कैरोर्ध्वम् ऊर्ध्वम् नो नुद्रे नुद्र उत्सधिम् उत्सधिम् पिबध्यै उत्सधिमित्युत्सधिम् पिबध्या इति पिबध्यै एतद्यत् यन्न न योजहतम् योजहतमचेति अजेति सस्वः सस्वर्ह हयत् यन्महरुतः मरुतो गोतः गोतः मोपः वजति वः पश्यन् हिरण्यचक्रान् हिरण्यचक्राणयो दंष्ट्रान् हिरण्यचक्रानिति हिरण्यचक्रान् अयो दंष्ट्रान् विधावातः अयो दंष्ट्रानित्यजाः दंष्ट्रान् विधावातो वराहून् विधावातजते विधावहतः वराहूनिति वराहून् एषा स्यावाः वो मरुतः मरुतोऽनुभर्त्री अनुभर्त्रे प्रति अनुभर्त्रेत्यानुभर्त्रे प्रतिष्ठोभते स्तोभति वाघताः वाघतो न वाणी वाणीति वाणी अस्तोभजत्वृथा वृथा आसाम् आसामनु अनुस्वधाम् स्वधाम् गभस्त्योः गभस्त्योरिति गभस्त्योः आनाः नो भद्राः भद्राः कृतः कृतः वो यन्तु यन्तु विश्वताः विश्वतो दब्धासः अदब्धासो अपारीतासः अपहरीतास बुद्भिदाः अपारीतासरित्यपारीतासः बुद्भिदयत्यतुद्भिदाः देवानाः नो यथा यथा सतम् सतवित् यद्वृधे वृधे असन् असन्नप्रायुवः अप्रायुवो रक्षिताराः अप्रायुवयत्यप्रायुवः रक्षितारो दिवे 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 दिवयति दिवे दिवे देवानाम् भद्रा भद्रा सुपतिः सुमतिर्योजता सुमतिर्ते सुमतिः योजताम् देवानाम् रुचियतामित्रोजयताम्। देवानां रातिः रातिरभि अभिनाः नोनि निवर्तताम् वर्ततामिति वर्तताम् देवानां सख्यम् सख्यमुप उपसेतिमा वयम् देवाः देवानाः न आयुः आयुः प्रतिहिरन्तु तिरन्तु जीवसे जीवस इति जीवसे तान् पूर्वाजा निविदा आहूमहे निविदेति निविदा होमहे वयम् भगम् मित्रमदितिम् अदितिम् दक्षम् दक्षामस्रिधम् अस्रिधमित्यस्रिधम् अर्यमनम् वरुणम् सोमम् सोमामश्विना अश्विना सरस्वती नः सुभगा मयाः सुभगेति सुभगा मयस्करत् करतिः करत् तन्नाः नो वाताः वातो मयोभुवातु मयोभिति मयः भो वातु भेषजम् तत् तन्माता माता पृथिवी तत् तत्पिता पिता द्यौः द्योरिति द्यौः तद्ग्रावानः सोमसुताः सोमसुतो मयोभुवाः सोमसुतगिति सोमसुताः मयोभुवस्तत् मयोभुवयते मयः भुवाः तदश्विना अश्विना शृणुतम् धिष्ण्या युवमिति युवम् तमीशानम् ईशानम् जगातस्तस्थुषाः तस्थुषस्पतिम् पतिम् धियम् जिन्वमवासे धियम् जिन्वमिति धियम् जिन्वम् अवहसे होमहे वयमिति वयम् पूषाणाः नो यथा वेदसामसत् असद्वृधे वृधे रक्षिता पायुररब्धः अरब्धः स्वस्तजति स्वस्तजे स्वस्तिनाः न इन्द्राः इन्द्रो वृद्धश्रहवाः स्वस्ति वृद्धश्रवाजिति वृद्धश्रहवाः स्वस्तिनाः नः पूषा विश्ववेदाः विश्ववेदा इति विश्ववेदाः स्वस्तिनाः नस्तार्क्ष्याः तार्क्ष्यो अरिष्टनेमिः स्वस्ति अरिष्टनेमिरित्यरिष्टनेमिः स्वस्तिनाः नो बृहस्पतिर्दधातु दधात्वितिः दधातु पृषादश्वा मरुताः पृषादश्वा इति पृषाद् अश्वाः मरुतः पृश्निः मातरः शुभं वा आनः पृश्नि मातर इति पृश्नि मातरः शुभं या वा आनो विदथे एषु शुभं या वा आन इति शुभं या वा आनः विदथे एषु जग्माज इति जग्माजः अग्निजिह्वा मनावः अग्निजिह्वारित्यग्निजिह्वाः मनावः सूरः चक्षसः सूरचक्षसो विश्वे सूरः चक्षस इति सूरचक्षसः विश्वे नः नो देवाः देवा अवसा आगहवन् गमन्निह इहेतीह भद्रम् कर्णेभिः शृणुयाम देवाः देवा भद्रम् पश्येमाक्षभिः अक्षभिर्यदत्राः अक्षभिरित्यक्षभिः यदत्रा इति यदत्राः स्थिरैरङ्गैः अङ्गैस्तुष्टुवांसाः तुष्टुवांसस्तनूभिः तुस्तुवांसरिति तुस्तुवांसाः तनूभिर्वि व्याशेम वशेम देवहितम् देवहितं यत् देवहितमिति देवाहितं यदायोः आयुरित्यायोः शतमित् इन्नु नु शरदाः शरदो अन्ति हि देवाः देवा यत्र आनः नश्चक्रा जरसम् तनूनामिति तनूनाम् पुत्रासो यत्र पितराः पितरो भवन्ति वा मानाः नो मध्या रीरिषतायोः रिरिषतेति रिरिषत आयुर्गन्तोः गन्तोरिति गन्तोः अदितिर्द्यौः द्यौरदितिः अदितिरन्तरिक्षम् अन्तरिक्षमदितिः अदितिर्माता माता सह स पिता सह स पुत्रः पुत्र इति पुत्रः विश्वे देवाः देवा अदितिः अदितिः पञ्चजनाः जना अदितिः अदितिर्जातम् जातमदितिः अदितिर्जनित्वम् जनित्वमिति जनित्वम् वृजनीतीनाः वृजनीतीत्रोजनीति नो वरुणः वरुणो मित्रः मित्रो नयतु विद्वान् विद्वानिति विद्वान् अर्यमा देवैः देवैः सदोषाः सदोषा इति सा दोषाः ते हि वस्वाः वस्वो वसापानाः वसापानास्ते ते अप्रामूराः अप्रामूरा महोभिः अप्रामूरा इत्यप्रमूराः महोभिरिति महाभिः प्रता रक्षन्ते रक्षन्ते विश्वाः विश्वाहेति विश्वाः ते अस्मभ्यं शर्म यंसन्नमृताः अमृता मर्त्येभ्यः मर्त्येभ्य इति मर्त्येभ्यः बाधामाना अपद्विषाः द्विष इति द्विषाः विनाः नः पथः पथः सुविताय सुविताय चियन्तु चियन्त्विन्द्राः इन्द्रो मरुताः मरुत इति मरुताः पूषा भगाः भगो वन्द्या आस इति वन्द्या आसः उतनाः नो धियाः धियो गो अग्राः पूषन् गो अग्रा इति गो अग्राः पूषन् विष्णो विष्णवे वह जावः विष्णो इति विष्णो एवः जावयत्येव जावः कर्ता आनः न स्वस्तिमताः स्वस्तिमतजति स्वस्तिमताः मधुवाताः वाता ऋतायते ऋतायते मधु ऋतयतयत्ऋतयते मधुक्षरन्ति चरन्ति सिन्धावः सिन्धाव इति सिन्धावः माध्वीर्णः नः सन्तो सन्तोषाधीः ओषाधीरित्योषाधीः मधुनक्तम् नक्तः मुता उतोषसाः उषसो मधुमत् मधुमत्पार्थिवम् मधुमदिति मधुमत् पार्थिवम् रदाः रज इति रदाः मधुद्यौः द्योरस्तु अस्तु नः पिता पितेति पिता मधुमान्नः मधुमानिति मधुमान् नो वनस्पतिः वनस्पतिर्मधुमान् मधुमान् अस्तु मधुमानिति मधुमान् अस्तु सूर्याः सूर्य इति सूर्याः माध्वीर्गावाः गावो भवन्तु भवन्तु नः नयति हितः शन्नाः नो मित्रः मित्रः शं वरुणः वरुणः शन्नाः नो भवतु भवत्वर्यमा अर्यमेत्यर्यमा शन्नाः नजिन्द्राः इन्द्रो बृहस्पतिः बृहस्पतिः शन्नाः नो विष्णोः विष्णोरुक्रमः उरुक्रमयत्योरुक्रमः त्वं सोम सोमप्रा प्रतिकितः चिकितो मनीषा मनीषा त्वं प्रतिष्ठमनो अधुनेषि नेषि पन्था पन्थामिति पन्था तव प्रणीति प्रणीति पितराः प्रणीतीति प्राणीति पितरो नः न इन्दो देवेषु इन्दो इति इन्दो देवेषु रत्नम् रत्नमभजन्त अभजन्त धीरा आह धीरा इति धीरा आह त्वं सोमक्रतुभिः क्रतुभिः सुक्रतोः क्रतुभिरिति क्रतुभिः सुक्रतुर्भोः सुक्रतुर्ते सुक्रतोः भोस्त्वं त्वं दक्षैः दक्षैः सुरक्षाः सुरक्षो विश्ववेदाः सुरक्षयति सुदक्षाः विश्ववेदा इति विश्ववेदाः त्वं वृषा वृषा वृषत्वेभिः वृषत्वेभिर्महित्वा वृषत्वेभिरिति वृषत्वेभिः महित्वा द्युम्नेभिः महित्वेति महित्वा द्युम्नेभिर्द्युम्ने द्युम्न्या भवः अभवो नृचक्षाः नृचक्षा इति नृचक्षाः राज्ञो नु ते वरुणस्य व्रतानि बृहत् बृहद्गाभीरम् गभीरम् तव सोमधाव धामेति धाम श्रुतिष्ट्वाम् त्वमहसि असि प्रजः प्रियो न मित्रः मित्रो दक्षाय्याः दक्षाय्यो अर्यमेव आसि अर्यमेवेत्यर्यमा इव असि सोम सोमेति सोम या ते धामानि दिवि या पृथिव्यां या पर्वतेष्वोषाधीषु। ओषाधीष्वप्सु अप्स्वित्यप्सु तेभिर्नः नो विश्वैः विश्वैः सुमनाः सुमना अहेलन् सुमना इति सुमनाः अहेलन् राजन् राजन् सोम सोम प्रति प्रति हव्या हव्या गृभाय गृभायेति गृभाय त्वं सोम सोमासि असि सत्पातिः सत्पातिस्त्वं सत्पातिरिति सत्पातिः त्वं राजा राजोत उत वृत्रः वृत्रहेति वृत्रः त्वं भद्रः भद्रो असि असि क्रतोः क्रतुरिति क्रतोः त्वं च सोम सोमनः नो वशाः वशो जीवातुम् जीवातुम् न मरामहे मरामः इति मरामहे प्रियस्तोऽत्र वनस्पतेः प्रियस्तोऽत्रजति प्रियास्तोऽत्रः वनस्पतिरिति वनस्पतेः त्वं सोम सोममहे महे भगम् भगम् त्वं त्वं योने योनः ऋतायते ऋतायत यत्कृतायते दक्षं दधासि दधासि जीवसे जीवस इति जीवसे त्वन्नाः नः सोम सोम विश्वताः विश्वतो रक्षा रक्षा आराजन् राजन्नघायतः अघयत यत्याघयतः ऋष्येत् ऋष्येत् त्वावातः त्वावातः सखा त्वावातयति त्वावातः सखेति सखा सोमयाः यास्ते ते मयोभुवाः मयोभुवा ऊतयाः मयोभुवयते मयः भुवाः ऊतयः सन्ति सन्ति दाशुषे दाशुष इति दाशुषे आभिर्नः नोऽविता अविता भव भवेति भव इमं यज्ञं यज्ञमिदम् इदं वचाः वचो जुजुषानः जुजुषान उपागाहि उपागहीत्युपा आगाहि सोमत्वं त्वन्नाः नो वृधे वृधे भाव भवेति भव सोमा गीर्भिः गीर्भिष्ट्वा गीर्भिरिति गेभिः त्वा वयं वयं वर्धया आवः वर्धया आवो वचो विदाः वचो विदयते वचः विदाः सुमृळीको नाः सुमृळीकयते सुमृळीकः आवीश आवीश विषयतिः पिता गजस्फानो अमीवः गजस्फान इति गजस्फानाः अमीवः वसुवित् अमीवहेत्यामीवः वसुवित् पुष्टिवर्धानः वसुविदिते वसुवित् पुष्टिवर्धानयते पुष्टिवर्धानः सुमित्रः सोम सुमित्रयते सुमित्रः सोमनः नो भव भवेति भव सोमा रारन्धि रारन्धिनाः ररन्धीति ररन्धि नो हृदि हृदि गावाः गावो न यवहसेषु यवासेष्वा येत्या मर्या इव स्वे मर्या इवेति मर्याः इव स्व ओक्ये ओक्या अयत्योक्ये यः सोम सोमसख्ये सख्ये तव तव रारणात् रारणाद्देव ररनदिति ररणात् देवमर्त्याः मर्त्य इति मर्त्याः तं दक्षाः दक्षः सतते सतते कविः कविरिति कविः उरुष्याणाः नो अभिशस्तेः अभिशस्तेः सोम अभिशस्तेरित्यभिशस्तेः सोमनि निपाहि पाह्यंहासः अंहातरित्यंहातः सखा सुषेवाः सुषेवाः एधि सुषेवचते सुषेवाः यधिनः नदितेनः आप्यायस्व प्यायस्वसं समे एतु एतु ते विश्वताः विश्वतः सोम सोमवृष्ट्यम् वृष्ट्यमिति वृष्ट्यम् भवावाचस्य वाजस्य सङ्गथे सङ्गथ इति सङ्गथे आप्यायस्व प्यायस्व मदिन्तम मदिन्तम सोम मदिन्तमेति मदिन्तम सोम विश्वेभिः विश्वेभिरंशुभिः अंशुभिरित्यंशुभिः भवानः नः सुश्रवस्तमः सुश्रवस्तमः सखा सुश्रवस्तमयते सुश्रवाः तमः सखा वृधे वृध इति वृधे सन्ते ते पजांसि सं समोयन्तो ऊङ्गित्यो यन्तु वाजाः वाजाः सं संवृष्ण्या आनि वृष्ट्या आन्यभिमातिशाः अभिमातिसः यत्याभिमातिसहाः आप्यायमानो अमृता आय आप्यायमानयत्याप्यायमानः अमृता आय सोम सोमदिवि। दिविश्रवांसि श्रवांस्युत्तमानि उत्तमानि धिष्व उत्तमानीत्युत्तमानि धिष्वेति धिष्व याते धामानि हविषा यदन्ति यदन्ति ता ते विश्वा विश्वा परिभूः परिभूरस्तु परिभूरति परिभूः अस्तु यज्ञम् यज्ञमिति यज्ञम् गजस्फानः प्रतरानः गजस्फानयति गजास्फानाः प्रतरानः सुवीराः प्रतराणयति प्रातराणः सुवीरो वीरः सुवीरयति सुवीराः अवीरः प्र अवीरहेत्यवीरः प्रचार चरा सोमा सोमदुर्यान् दुर्यानिति दुर्यान् सोमो धेनुम् धेनुम् सोमाः सोमो अर्वन्तम् अर्वन्तमाशुम् आशुम् सोमाः सोमो वीरम् वीरम् कर्मण्यम् कर्मण्यम् ददाति ददातीति ददाति सारण्यम् विरथ्यम् सरण्या सरण्यम् विरथ्यम् सभेजम् सभेजम् पितृश्रवातम् पितृश्रवाणयः पितृश्रवाणपिति पितृश्रवातम् यो ददा आशतस्मै तस्मा इत्यस्मै अदाहं युत्सु युत्सु प्रदानासु युत्स्विते युत्सु प्रदानासु पप्रिम् पप्रिम् स्वर्षाम् स्वर्षामप्साम् स्वस्सामिति स्वहसाम् अप्साम् वृजनस्य गोपाम् गोपामिति गोपाम् भरेषुदाम् सुक्षितिम् भरेषुदामिति भरेषुदाम् सुक्षितिम् सुश्रवासम् सुक्षितिमिति सुक्षितिम् सुश्रवासम् जयन्तम् सुश्रवासमिति सुश्रवासम् जयन्तम् त्वाम् त्वामनो अनुमदेम मदेम सोमा सोमेति सोमा त्वभिपाः इमा ओषाधीः ओषाधीः सोमा सोमविश्वाः विश्वास्त्वम् त्वमपः अपो अजनयः अजनयस्त्वम् त्वम् गाः गा इति गाः त्वमातः तन्थ आतः तन्थ तदन्थोरु उर्वा अन्तरिक्षम् अन्तरिक्षम् त्वम् त्वम् ज्योतिषा ज्योतिषापि वितमाः तमो अपवर्थ ववर्थेति ववर्थ देवेनानः नो मनसा देव देव सोम सोमराजः राजो भागम् भागम् सहसावन् सहसावन्नभि सहसावन्निति सहसावन् अभियुध्य युध्येति युध्य मा त्वा त्वातहनत् आतहनत् तनतीशीषे ईशीषे वीर्यस्य वीर्यस्योभयेभ्यः उभयेभ्यः प्रतिचिकित्सा चिकित्सा कविष्टौ कविष्टाविति इष्टौ एता उत्याः ओङ्गित्यो त्या उषसाः उषसः केतुम् केतुमक्रत अक्रत पूर्वे अर्धे अर्धे रजसः रजसो भाटुम् भाटमञ्जते अञ्जतजत्यञ्जते निष्कृण्वादा आयुधानीव निष्कृण्वादा इति निष्कृण्वादाः आयुधानीव धृष्णवाः आयुधानीवेत्यायुधानि इव धृष्णवः प्रतिगापाः गावोरुषीः अरुषीर्यन्ते यन्ति मातराः मातर इति मातराः उदः पप्तन् अपप्तन् अरुणाः अरुणा भानवाः भानवो वृथा स्वायुधाः स्वायुधो अरुषीः स्वायुध इति आयुधाः अरुषीर्गाः गाः युक्षत अयुक्षतेत्यः युक्षत अक्रन्नुषासाः उषासो वचनानि उषस यत्युषसाः वचनानि पूर्वथा रुषन्तम् पूर्वथेति पूर्वथा रुषन्तम् भानुम् भानुमरुषीः अरुषीररिष्टयोः अरिष्टजरित्यारिष्टयोः अर्चन्ति नारीः नारीरपसाः अपसो न विष्टिभिः विष्टिभिः समानेन विष्टिभिरिति विष्टिभिः समानेन योजनेन योजनेनापरावताः आपरावताः परावतजिते परावताः इषम् वहन्तीः वहन्ते सुकृते सुदानहवे सुकृत इति सुकृते सुदानवे विश्वा सुदानवजते सुदानहवे विश्वेत् इदः अहजदहमानाय यदहमानाय सुन्वते सुन्वत इति सुन्वते अधिपेषांसि पेषांसि वपते वपते नृतोरिव नृतोरिवाप नृतोरिवेति नृतोः इव अपोऽनुते। ऊर्णुते वक्षाः वक्षा उस्रेव वर्जाहम् उस्रेवेत्युस्रा इव वर्जाहमिति वर्जाहम् ज्योतिर्विश्वस्मै भुवनाय कृण्वते गावाः गावो न व्रजम् वि यो उषा आवर्तमाः आवरित्या आवह तम इति तमाः प्रत्यर्चिः अर्चिरुषहत् अस्या अदर्शि वितिष्ठते बाधाते कृष्णमभ्वम् अभ्वमित्यभ्वम् स्वरुन्न पेशाः पेशो विदथे एष्वञ्जन् अञ्जन् चित्रम् दिवो दुहिता भाडमश्रेत् अश्रेरित्यश्रेत् अत आरिष्मतमहसः तमहसस्पारम् पारमस्य अस्योषाः उषा उच्छन्ति वयुना कृणोतीति कृणोति श्रिये छन्दाः छन्दो न स्मयते विभाति सुप्रते एका विभाते विभाति सुप्रते एका सोपनसाय सुप्रतेकेते सोप्रते एका सोपनसाय आजीकः अजीकरित्याजीकः भास्वाति नेत्री सोनृता आनाम् दिवस्तः स्तवे दुहिता गोतामेभिरिति गोतामेभिः प्रजापातो नृपताः प्रजापातजति प्रजापातः नृपतो अश्वाबुद्ध्यान् नृपतजते नृपताः अश्वाबुद्ध्यानुषाः अश्वाबुद्ध्यानित्यश्वबुद्ध्यान् उषो गो अग्रानिति गो अग्रान् उपामासि मासि वाजानिति वाजान् उषस्तम् तमस्याम् अस्यां यथतम् सुवीरम् दासप्रहवर्गम् सुवीरमिते सुवीरम् दासप्रहवर्गम् रजिम् दासप्रवर्गमिते दासप्रहवर्गम् रजिमश्वाबुद्ध्यम् अश्वाबुद्ध्यमित्यश्वबुद्ध्यम् सुतम् सा श्रवः सुतम् सतेते सुतम् सहसा श्रवसा या विभासि वादप्रसूता विभासि वादप्रसूता सुभगे वादप्रसूतेति वादप्रसूता सुभगे बृहन्तम् सुभगजते सुभगे बृहन्तमिते बृहन्तम् विश्वा आन देवी भुवानाभिजक्ष्य अप्रतीचि अभिजक्ष्येत्याभिजक्ष्य प्रतीचे चक्षोरुर्विजा विभाति भातीति भाति विश्वम् जीवम् चरसे बोधयन्ति विश्वस्य वाचमपितत् अपितन्मनायोः मनायोरिति मनायोः पुनः पुनर्जायमाना पुनः पुनरिति पुनः जायमाना पुराणी समानम् वर्णमभि अभिशुम्भामाना शुम्भामानेति शुम्भामाना श्वघ्नेव कृत्नुः श्वघ्नेवेति श्वघ्ने इव कृत्नुर्विदाः विदा आमिनाना आमिनानामर्तस्य आमिनानेत्या आमिनाना मर्तस्य देवी जरयन्त्यायोः आयुरित्यायोः व्योन्मते दिवः व्योन्मते ते ओन्मते दिवो अन्ता आने अबोध्यप अपस्वसा आरम् सनुतः सरुतर्युः ज्योतीति ज्योति प्रमिनते पानुष्या प्रमिनते ते प्रमिनते मनुष्य आयुगानि योषा आजारस्य चक्षसापि विभाति भातीति भाति पशोन्न न चित्रा सुभगा अप्रधाना सुभगेति सुभगा प्रधाना सिन्धोः सिन्धुर्न क्षोदाः क्षोदा उर्विजावि यश्वैत् अश्वैरित्यश्वैत् अमेनते दैव्यानि व्रतानि सूर्यस्य चेति रश्मिभिर्दृशाना रश्मिभिर्ते रश्मिभिः दृशानेति दृशाना उषस्तत् तच्चित्रम्। चित्रमाभार आभार भरास्मभ्यम् अस्मभ्यम् वाजनीपते वाजनीपते ते वाजनीपते येन तोकम् तोकम् च तनहजम् च धामाहे धामाह इति धामाहे उषो अद्य अद्येह इह गोमते गोमत्यश्वा आपते गोमते ते गोमते अश्वा आपति विभावरे अश्वपतेत्यश्वपते विभावरे ते विभावरे रेवदस्मे अस्मे वि अस्मे यत्यस्मे यच्छ उच्छ सोनृतापते सोनृतापते ते सोनृतापते युक्ष्वाहि हि वा आजनीपते वाजनीपत्यश्वान् वाजनीपते ते वाजनीपते अश्वान् अद्य अद्यारुणान् अरुणान् उषः उषयत्योषः अथा आनः नो विश्वा विश्वा सौभागानि सौभागान्यावाह आवाह वहेतिः वः अश्विना वर्तिः वर्तिरस्मत् अस्मदा गोमहत् आगोमहत् गोमद्दस्रा गोमतिति गोमत् दस्रा हिरण्यवत् हिरण्यवदिति हिरण्यवत् अर्वाक् रथम् समहनसा समहनसानि समहनसेति स महनसा नियच्छतम् यच्छतमिति यच्छतम् याविच्छा इत्था श्लोकम् श्लोकमादिवः आदिवः दिवो ज्योतिः ज्योतिर्जना आय जना आय चक्रथोः चक्रथुरिति चक्रथोः आनाः न ऊर्जम् ऊर्जम् वहतम् वहतमश्विना अश्विना युवम् युवमिति युवम् एह इह देवा देवा मयो भुवा मयो भुवा दस्रा मयो भुवेति मयः भुवा दस्रा हिरण्यवर्तने हिरण्यवर्तने इति हिरण्यवर्तने उषर्बुधो वहन्तु उषर्बुधयत्युषः बुधाः वहन्तु सोमः पीतले सोमा पीतल इति सोमः पीतले अग्ने एषोमा विमम् इमम् सुमे मे शृणुतम् शृणुतम् बृहषणा वृषणा हवम् हवमिति हवम् प्रति सूक्तानि सूक्तानि हर्यतम् सूक्तानीति सूक्तानि हर्यतम् भवहतम् भवहतम् दाशुषे दाशुषे मजाः मय इति मजाः अग्ने एषो मायः यो अद्य अद्य वामिदम् इदम् वचाः वचः सपर्यते सपर्यते ते सपर्यते तस्मै धत्तम् धत्तम् सुवीर्यम् सुवीर्यम् गवाम् सुवीर्यपते सुवीर्यम् गवाम् पोषम् पोषम् स्वश्व्यम् स्वश्व्यमिते सु अश्व्यम् अग्ने एषो मायः य आहोतिम् आहोतिं यः आहोतिमित्याहोतिम् यो वाम् वाम् दाशात् दाशाद्धविष्कृतिम् हविः कृतमिति हविः कृतिम् स प्रजया प्रजया सुवीर्यम् प्रजगेति प्रजया सुवीर्यम् विश्वम् सुवीर्यमिति सुवीर्यम् विश्वमायोः आयुर्वि यष्णवत् अष्टवदित्यष्टवत् अग्ने एषो मा चेति चेति तत् तद्वीर्यम् वीर्यम् वां यत् यदमुष्णीतम् अमुष्णीतमवसम् अवसम् पणिम् पणिङ्गाः गा इति गाः अवा अहतिरतम् अतिरतम् वृथागस्य शेषाः शेषो विन्दतम् अविन्दतम् ज्योतिः ज्योतिरेकम् एकम् बहुभ्यः बहुभ्य इति बहुभ्यः युवमेतानि एतानि दिवि दिवि रोचनानि रोचनान्यग्निः अग्निश्च सोम सोमसक्रातु सक्रातु अधत्तम् सक्रातु इति सक्रतु अधत्तमित्याधत्तम् युवम् सिन्धून् सिन्धोऽङ्ग्रभिधस्तेः अभिधस्तेरवद्यात् अभिधस्तेरित्यभिधस्तेः अवद्यादग्नीशोमौ अग्नीशोमावमुञ्चतम् अमुञ्चतम् गृभीतान् गृभीतानिति गृभीतान् आन्यम् अन्यम् दिवः दिवो मा आतरिष्वा मातरिष्वा आजभार जभारामथ्नात् अमथ्नादन्यम् अन्यम् परि परिश्येनः श्येनो अद्रेः अद्रेरित्यद्रेः अग्नीशो वा ब्रह्मणा ब्रह्मणा वावृधाना वावृधानोरुम् ववृधानेति ववृधाना पुरुं यज्ञाय यज्ञाय चक्रतुः चक्रथुर्लोकम् ओङ्गित्यो लोकमिति लोकम्। अग्ने एषो मा हविषाः हविरः प्रस्थीतस्य वीतम् प्रस्थीतस्येति प्रस्थीतस्य वीतम् हर्यहतम् वृषणा जुषेथामिति जुषेथा सुशर्माणा स्ववसा सुशर्मानेति सुशर्माणा सुवासा हि स्ववसेति सु अवहसा हि भूतम् भूतमथ अथ आधत्तम् धत्तम् यतः पादाय शम् शंयोः योरितियोः यो अग्निशोमा हविषा सपर्यात् देवद्रीशा मनसा यः यो घृतेनेति घृतेन तस्य व्रतम् रक्षतम् पातमंहातः अंहासो विषे जना आज महि शर्मा यच्छतमिति यच्छतम् अग्ने एषो मा सवे एतसा सहोति सवे एतसेतसा वे एतसा सहोति वनतम् सहोदेति सहोति वनतम् गिर इति गिराः सन्दे देवत्रा पाभूवतुः देवत्रेति देवत्रा बभूवथुरिति बभूवतुः अग्ने एषो मा वनेन अनेन वां यो वां घृतेन दाशते दाशहति तस्मै दीदयतम् बृहदिति बृहत् अग्ने एषो मा विमानि इमानि नः नो युवम् हव्या जुजोषतम् जुजोषतमिति जुजोषतम् आया आतम् यातमुप उपहनः नः सचा सचेति सचा अग्ने एषो मा विवृतमर्वातः अर्वातो नः न आप्या आहजन्ताम् यायन्तामुसृजा आह हव्यसूदाः हव्यसूदयते हव्यसूदाः अस्मे बला आनि अस्मे यत्यस्मे बला आनि मघवत्सु धत्तम् मघवत्सुते मघवात्सु धत्तम् कृणुतम् नाः नो अध्वरम् षष्टिमन्तमिति षष्टिमन्तम् इमम् स्तोममर्हते जातवे एतसे रथामिव जातवे एतस इति जातवे एतसे रथामिव रथामिवेत रथम् इव सम्माहेव महेवा मनीषडेति मनीषजा भद्रा हि हिनाः नः प्रमहतिरस्य प्रमातरिति प्रमातिः अस्य संसति संसज्जग्ने संसतीति सांसति अग्ने सख्ये मा रीषामा वयम् तपेति तप यस्मै त्वमायजासे आयजासे सः आयजासजत्या यजासे सा आधति साधत्यनर्वा अनर्वा क्षेति दधाते सुवीर्यमिते सुवीर्यम् सतो तूतावता नैनम् एनमश्नोति अश्नोत्यंहतिः अंहतिरग्ने अग्ने सख्ये मारीषामा भजन्तव शकेमत्वा त्वा समिधम् साधया समिधमिति सामिधम् साधयाधिजाः धिजस्त्वे त्वे देवाः त्वे इति त्वे देवा हविः हविरहदन्ति हदन्त्याहूतम् आहूतमित्याहूतम् आदित्यान् आवाह वहतान् तान् हि यो उष्मसि उष्मस्यग्ने अग्ने सख्ये मारीषामा भजन्तव भरा आमेध्वम् इध्वम् कृणवा आवा हवींषि ते चितयन्तः पर्वणा पर्वणा वयम् पर्वणा पर्वणेति पर्वणा पर्वणा वयमिति वयम् जीवातावे प्रतरम् स आधजा प्रतरमिति प्रतरम् साधजाधिजाः धियोऽग्ने अग्ने सख्ये मारीषामा भजन्तव विशाम् गोपा अस्य चरन्ति जन्तवाः जन्तवो द्विपच्च द्विपदिति द्विपत् च यत् यदुत उत चतुष्पत् तुभेः चतुःपदिति चतुःपत् अक्तुभिरित्यक्तुभिः चित्रः प्राकेतः। प्रकेत उषसाः प्रकेतयति प्रकेतः उषसो महान् महासि अस्यग्ने अग्ने सख्ये मारीषा वा वदन्तव तमद्धर्युः अद्धर्युरुत उत होता होता आसि असि पूर्व्यः पूर्व्यः प्रशास्ता प्रशास्ता पोता प्रशास्तेति प्रशास्ता पोता जनुषा जनुषा पुरोहितः पुरोहित इति पुरोहितः विश्वा विद्वान् विद्वान् आर्त्विज्या आर्त्विज्या धीरा धीर पुष्यसे पुष्यस्यग्ने अग्ने सख्ये मारीषा वा विदन्तव यो विश्वतः विश्वतः सुप्रतीकः सुप्रतीकः सदृङ् सुप्रतीकजते सुप्रतीकः सदृङ्गसे सदृङ्गते सादृङ् असि दूरे दूरे चित् चित्सन् सन्तलितिः वा तलिति वाति तलिति वेति तलित इव अतिः रोचसे रोचस इति रोचसे रात्र्य अश्चित् चिदन्धाः अन्धो अति अतिः देव देव पश्यसे पश्यस्यग्ने अग्ने सख्ये मारीहिता वा भजन्तव पूर्वो देवाः देवा भवतु भवतु सुन्वतः सुन्वतो रथाः रथोऽस्माकम् अस्माकं शंसाः शंसो अभि अभ्यस्तु अस्तु दोभ्याः दुध्या अजते दोभ्याः तथा च आनीत आचा आनीत जानीतोत उत पुष्यत पुष्यता वचाः वचोऽग्ने अग्ने सख्ये मारीषा वा भजन्तव वधेर्दुःशंसाद् दुःशंसाम् अप दुःशंसानिति दुःशंसाद् अपदोढ्याः दोढ्यो जहि दुर्भ्या अजते दोभ्याः जहि दूरे दूरे वा ये अन्ति अन्तिः वा केचित् चिरतृणाः अतृणयत्यतृणाः अथ आयज्ञाय यज्ञाय गृणते गृणते सुखम् सुखम् क्रोधे सुखमिते सुखम् हृद्यग्ने अग्ने सख्ये मारीषा मा भजन्तव यदयुक्थाः अयुक्था अरुषा अरुषा रोहिता रोहिता रथे रथे वातः चूता वृषभस्य एव वाता जूतेति वातः जूता वृषभस्य एव ते वृषभस्येवेति वृषभस्य इव ते रवाः रव इति रवाः आदिन्वसि इन्वसि वनिनाः वनिनो धूमके एतुना धूमके एतुनाग्ने धूमके एतुनेति धूमके एतुना अग्ने सख्ये मारीषा वा भजन्तव अध स्वनात् स्वनादुत उत बिभ्युः बिभ्युः पतत्रिणाः पतत्रिणो द्रप्साः द्रप्सा यत् यत्ते ते यवसादाः यवसादोऽपि यवसादयते यवसा अदाः यस्थिरन् अस्थिरन्नित्यस्थिरन् सुगं तत् सुगमिति सुगं तत्ते ते तावकेभ्यः तावकेभ्यो रथेभ्यः रथेभ्योऽग्ने अग्ने सख्ये मारीहिता वा भजन्तव अयं मित्रस्य मित्रस्य वरुणस्य धाजसे धाजासेव जाताम् अवजाताम् मरुताम् अवजातामित्यावजाताम् मरुताम् हेळाः हेलो अद्भूतः अद्भूत यत्यद्भूतः मृणासु सुनाः नो भूतो भूत्वे एषाम् येषाम् मनाः मनः पुनः पुनरग्ने अग्ने सख्ये मारीहिता मा भजन्तव देवो देवानाम् देवानामसि असि मित्रः मित्रो अद्भूतः अद्भूतो वसोः वसुर्वसोः वसो नामसि असि चारोः चारोरध्वरे अध्वरयत्यध्वरे शर्मन् स्याम स्याम तव तव सप्रथस्तमे सप्रथस्तमेऽग्ने सप्रथस्तमजते सप्रथाः तमे अग्ने सख्ये मारीहिता मा भजन्तव तत्ते ते भद्रम् भद्रं यत् यत् समिद्धः समिद्धः स्वे समिद्ध इति सामिद्धः स्वे तमे तमे सोमा आहुतः सोमा आहुतो जटासे सोमा आहुत इति सोम आहुतः जडहसे मृळयत्तामः मृळयत्तामजते मृळयत्तामः तथा आसि रत्नम् रत्नम् द्रवीणम् द्रवीणम् च दाशुषे दाशुषेऽग्ने अग्ने सख्ये मारीहिता मा भजन्तव यस्मै त्वम् त्वं सुद्रविणः सुद्रविणो ददा आशः सुद्रविणगिते सुद्रविणः तदा अहशो नागास्त्वम् अनागास्त्वमहरिते अनागास्त्वमित्यानागाः त्वम् हरिते सर्वता आत सर्वता तेति सर्वता आत यम् भद्रेण भद्रेण शवहसा चोदजा आसि प्रजावहता प्रजापाता राधासा प्रजापतेति प्रजावहता राधासा ते स्याम स्यामेति स्याम स त्वम् त्वमग्ने अग्ने सौभगत्वस्य विद्वान् सौभगत्वस्येति सौभगत्वस्य विद्वान् अस्माकम् अस्माकमायोः आयुः प्रतिहिर तिरेह इह ते एव देवेति हि देव तन्नाः नो मित्रः मित्रो बरुहुणः बरुहुणो मामहन्तामदीतिः ममहन्तामिति ममहन्ताम् अदेतिः सिन्धोः सिन्धुः पृथिवी पृथिवी उत उदद्योः द्योरिद्योः हरिः ओम्। इति प्रथमाष्टके षष्ठोऽध्यायः। ஸ்ரீ குருப்யோ நமஹ. ஸ்ரீ ஆச்சாரியர்களுடைய பரிபூர்ண அனுகிரகத்தோடு இந்த ஆஸ்திக தர்மம் என்றதான இந்த ஸ்தாபனமானது ஆஸ்திக மகாஜனங்கள் அனைவருக்கும் பலவிதமான சத்காரியங்களில் ஈடுபடும்படியாக பிரேரணை பண்ணி வருது. அந்த ரீதியில் முக்கியமாக நமக்கு சந்தியாவந்தனமானது ரொம்ப முக்கியமானது. ஸ்ரீ ஆச்சாரியருடைய உத்தரவின் பேரில் திராவிட சம்பிரதாயம் தமிழ், சமஸ்கிருதம், மலையாள மொழிகளிலும், ஆந்திர சம்பிரதாயம் தமிழ், சமஸ்கிருதம், தெலுங்கு லிபிகளிலும் இந்த புஸ்தகமானது வெளியிடப்பட்டுள்ளது. மேலும் இந்த கர்மாக்களை செய்வதற்கு பஞ்சாங்கம் மிகவும் முக்கியமானது. அந்த பஞ்சாங்கமானது வாக்கிய முறைகளிலும் திருக்கணித முறைகளிலும் கணிக்கப்பட்டு பாரம்பரியமாக வருகிறது. அது நாம் இருக்கும் இடத்தின் சூரிய உதயத்தை மையமாக கொண்டோ அல்லது சமீபத்திய இடத்தின் சூரிய உதயத்தை மையமாக கொண்டோ கணிக்கப்பட்டு இருந்தால்தான் சரியான ஒரு அது கணிதமானது பூர்ணமாக இருக்கும் என்பதனால் நமது ஆஸ்திக தர்மம் பப்ளிகேஷன் மூலமாக இந்தியாவின் முக்கிய நகரங்களான சென்னை, மும்பை, டெல்லி, கல்கத்தா, பெங்களூர், ஹைதராபாத் மற்றும் கோயம்புத்தூர், மதுரை, தஞ்சாவூர் போன்ற நகரங்களுக்கும் சேர்த்தும் 9 இடங்களுக்காக இந்த பஞ்சாங்கம் அளிக்கப்பட்டு கடைகளிலும் ஸ்தாபனங்களிலும் மட்டங்களிலும் மேலும் நேரடியாகவும் விற்பனை செய்து வருகிறோம். அனைவரும் அதனை பெற்று கர்மாக்களை சரிவர செய்யுமாறு கேட்டுக்கொள்கிறோம். அனைவரும் ஆஸ்திகதர்மம்.org என்னும் இணையதளத்தின் மூலமாக நாம் அதில் இருக்கக்கூடியதான விடயங்களை பெற்றுக்கொண்டு மேலும் சந்தேகங்கள் இதற்கு 9940100056 என்ற நம்பருக்கு வாய்ஸ் மெசேஜ் செய்து வாட்ஸ்அப் மூலமாக வாய்ஸ் மெசேஜ் செய்து தங்களை சந்தேகங்களை போக்கிக் கொண்டு இந்த இணையதளத்தின் மூலமாக வெளியிடப்பட்டுள்ள ஆவணிவட்ட சங்கல்பம், தர்ப்பண சங்கல்பங்கள், விரத பூஜா சங்கல்பங்களையும் பெற்று அனைவரும் கர்மாக்களை செய்வோம், பலனை அடைவோம், பிறவி பயனை அடைவோமாக. ஹரஹர சங்கர, ஜெய் ஜெய்சங்கரா.